व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेपि विद्वांसः समेपि सहृदयाः जिज्ञासवः छात्राः अन्ये सर्वे जिज्ञासवः सहृदयाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः डॉक्टर राजकुमारः एतस्मिन् महाभाष्यव्याख्याने समेषां स्वागतं वर्तते। ऋल्ऋक् इति सूत्रभाष्यस्य व्याख्यानं साम्प्रतं प्रचलति। अद्य तस्मिन् विषये एव विचारः प्रवर्तते। अतीतदिने समाने चार्थे शास्त्रान्वितः अशास्त्रान्वितस्य निवर्तको भवति तद् यथा देवदत्त शब्दः देवदीर्ण शब्द निवर्तयति न गाव्यादीन् इति विषये प्रतिपादितमासीत्। अर्थात् समानार्थकः एव शब्दः यः भवति तत्र यः शास्त्रान्वितः साधु शब्दः सः अशास्त्रान्वितस्य निवर्तकः भवति। यथा देवदत्तः साधु शब्दः वर्तते सः असाधु शब्दस्य देवदीर्ण शब्दस्य निवर्तकः भवति। गावि गोणि गोपो तलिका एतेषां शब्दानां निवर्तकः न भवति भिन्नार्थकत्वात् इति प्रतिपादितम् आसीत्। अधुना अन्यत वार्तिकं वार्तिककार्यस्य वर्तते। अनुकरणं शिष्टाशिष्टप्रतिषिद्धेषु यथा लौकिकवेदिकेषु। अनुकरणं कस्य उचितं भवति साधु भवति। यतो हि अनुकरणविषये प्रसङ्गः वर्तते। यथा ऋतक् लृतक् इत्यस्य अनुकरणं, रिफिड् रिफिड् लिफिड् लिफिड् इत्यस्य अनुकरणम् इति विषये ह्यस्तने चर्चा सञ्जाता। तो तर्हि कीदृशम् अनुकरणं साधु भवति, कीदृशम् अनुकरणम् असाधु भवति, कीदृशम् अनुकरणं न साधु भवति न साधु भवति, अर्थात् न च प्रतिषिद्धं भवति न च अप्रतिषिद्धं भवति इत्येतस्मिन् विषये भगवान् भाष्यकारः सम्यक्तया प्रामाणिकं विचारं विददाति। अनुकरणं हि शिष्टस्य साधु भवति। अशिष्टा प्रतिषिद्धस्य वा नैव तद्दोषाय भवति नाभ्युदयाय यथा लौकिकेषु वैदिकेषु च कृतान्तेषु। एतस्याः पङ्क्तेः तात्पर्यं किमस्ति? अनुकरणम् अनुक्रियते यत् तत् अनुकरणम् अनुक्रियते नाम तदवत् तत् कार्यं विधीयते। एकं मुख्यं कार्यं भवति यस्य विधानं शास्त्रेण प्राप्तं वर्तते। तदवत् तथैव कश्चन तत् कार्यं विदधाति तद्दृष्ट्वा तर्हि तत् कार्यं तस्य अनुकरणं भवति। प्रायः लोके दृश्यते कश्चन शिशुः भवति, तस्य मोदाय तस्य पिता माता वा तस्य शिशोः अनुकरणं तस्य चलनस्य तस्य कथनस्य कुर्वन्ति। तो मुख्यं तत् यत् कार्यं तत् शिशोः भवति। मातुः पितुः यत् कार्यं तच्च तस्य शिशोः अनुकरणं भवति। एवं रूपेण तत् अनुकरणम्। एतादृशम् अनुकरणं तत्र लोकव्यवहारेपि दृश्यते, शास्त्रव्यवहारेपि दृश्यते। तत्र द्विविधं त्रिविधं वर्तते। एकम् अनुकरणं भवति शिष्टस्य,
एकम अनुकरणम भवति अशिष्टस्य, तो शिष्टस्य यत् अनुकरणम तत् पुण्याय भवति, अशिष्ट यत् अनुकरणम तत् पापाय भवति। यत् अशिष्टा प्रतिषिद्धम, यत् अशिष्टानाचरितम अथ च अप्रतिषिद्धम शास्त्रैः प्रतिषिद्धम नास्ति, तस्य अनुकरणेन न च दोषः भवति न च पुण्यं भवति इति भगवता भाष्यकारेण प्रतिपादितमत्र। अतएव यथा लौकिकेषु वैदिकेषु कृतान्तेषु, कृतान्तेषु नाम सिद्धान्तेषु, कृतशब्दः सिद्धान्तशब्दः एतौ पर्यायवाचिनौ भवतः। तत्र पूर्वं लोकस्य उदाहरणं भगवान् भाष्यकारः ददाति। लोके तावत् य एवम् असौ ददाति, य एवम् असौ यजते, य एवम् असौ अधीते, तस्य अनुकूर्वन् दद्याच्च यजेत वा अधीयीत च सोऽपि अभ्युदयेन युज्यते। अर्थात लोके दानस्य अति महिमा वर्तते। यतो हि दानेन धनस्य शुद्धिर्भवति, तपसा आत्मनः शुद्धि भवति, दानेन तत्र धनस्य शुद्धिर्भवति, यागेन तत्र संपूर्णस्य समाजस्य शुद्धिर्भवति। अतएव दान विषये पूर्वं भगवता भाष्यकारेण अत्र प्रतिपादितं। य एवं असौ ददाति, य एवं असौ अधीते, अध्ययनेनैव जनस्य सर्वे गुणाः परिपुष्टाः संस्कृताश्च भवन्ति इति कृत्वा अधीते इति कथितं वर्तते। अध्ययनं विना बुद्धेः वैशद्यं न भवति इति कृत्वा अध्ययन विषये कथितं वर्तते। य एवम् असौ अधीते, य एवम् असौ, अतएव तत्र अनुकरणे विषये अपि तत्र दानस्य, यागस्य, अध्ययनस्य विषये चर्चा कृता वर्तते। अन्येपि विषयाः भवन्ति, तेषां चर्चा भगवता भाष्यकारेण कथं न कृता अत्र इति कश्चन प्रश्नः भवितुमर्हति। तात्पर्यं तदैव वर्तते। यत् समाजे दानस्य सर्वाधिकं महत्त्वं वर्तते, तेन ये तत्र दीनाः सन्ति अथवा ये ते येषां कृते तस्य धनस्य आवश्यकता वर्तते, तेभ्यः दानेन तेषां पोषणं भवति इति कृत्वा दानविषये पूर्वं चिन्तितं वर्तते। अनन्तरं तत्र इष्टाः भोगाः ये सन्ति तेषां प्राप्तिः कस्मात् स्थानात् भवति? देवात्। तत्र गीतायां तथा प्रतिपादितं वर्तते, यज्ञभाविताः देवाः अस्मभ्यम् इष्टान् प्रयच्छन्ति इति कृत्वा यजते इति लिखितं वर्तते। अनन्तरं यथा अस्माभिः उक्तं, बुद्धिवैशद्याय अध्ययनं समेषां कृते अतीव आवश्यकं वर्तते इति कृत्वा य एवम् असौ अधीते इत्युक्तं वर्तते। यद्यपि कश्चन एवं भूतः क्रमः नास्ति, पूर्वं दानं दातव्यम्, अनन्तरं यागः करणीयः, अनन्तरम् अध्ययनं करणीयम्, एवं नास्ति। क्रमः नास्ति एतादृशः। क्रमस्तु अत्र अनादरणीयः। यतो हि पूर्वम् अध्ययनम्, अनन्तरं तत्र दानादिकं, यतो हि दानं तत्र यज्ञस्यापि अङ्गं वर्तते इति कृत्वा दानम् अनन्तरं यागः, एवं रूपेण तत् कश्चन क्रमः तत्र स्थापयितुं शक्यते। अतः अत्र क्रमः नादरणीयः वर्तते। तत्र उदाहरणविषये चिन्तनं वर्तते। एतानि उदाहरणानि कथं दत्तानि वर्तन्ते, एतस्य विषये किञ्चित् चिन्तनं तत्र कर्तुं शक्यते। अतएव तस्य अनुकुर्वन् दद्यात्
यजेत वा अधीयेत स अभ्युदयेन युज्यते। तात्पर्यं किम्? तत्र सुकर्मणाम् अनुकरणेन सुकर्मजन्यं सुकर्म विधानजन्यं यत् पुण्यं तत् मुख्य कर्तरि अपि भवति, अनुकर्तरि अपि भवति। अस्मात् हेतोः सोऽभ्युदयेन युज्यते इत्युक्तं वर्तते। इति तु समाज विषयादृशं चिन्तनं वर्तते, तद्दृष्ट्वा लोके तावत् इति तत्र उदाहृतम्। अनन्तरं वेदेपि इत्युल्लिखितं वर्तते। वेदे तावत् यागप्रक्रिया सम्पूर्णा तत्र भवति। अत्रापि यागविषयेण इति कृत्वा तत्र श्रौतयागः एव यागः। स्मार्तयागाः त केवलं तत्र आराधनारूपाः वर्तन्ते इति कृत्वा तेषां केवलं याग इति व्यवहारः यः भवति स तत्र आरोपितरूपेण भवति। यदा अथवा तत्र अपि याग इति व्यवहारः कर्तुं शक्यते, यतो हविर्याग इति रूपेण तेषां तथा ग्रहणं भवति। एवं कृत्वा तेषामपि ग्रहणं भवति, किन्तु पूजायाः अङ्गानि भवन्ति एतानि यज्ञकर्माणि। अतएव अत्र वेदविषये यत् अत्र उदाहरणं दत्तं वर्तते तत्र श्रौतयागविषये, श्रौतयागविषये अपि तत्र श्रौतयागाः अपि भिन्ना भिन्ना भवन्ति, तत्रैव सत्रयागाः अपि भवन्ति कृत्वा सत्रयागविषये अत्र उदाहरणं वर्तते। यतो हि सत्रयागस्य आयोजनविषये केवलं ऋषीणां समूहः एव तत्र मुख्यः भवति इति कृत्वा वेदेपि य एवं विश्वसृजः सत्राणि अध्यासते इति तेषाम् अनुकुर्वन् तद्वत् सत्राणि अध्यासीत सोऽपि अभ्युदयेन युज्यते। सत्रयागः विश्वसृजः सत्राणि अध्यासते। तत्र एतद् वाक्यं वस्तुतः भाष्यकार्यं नास्ति। तत्र कात्यायनादि श्रौतसूत्रेषु तत्र फलश्रुतिकथनविषये एवं भूतानि वाक्यानि तत्र कथितानि सन्ति। तेषामेव अनुवादः वर्तते। य एवं विश्वसृजः सत्राणि, विश्वसृक् नामकः यः यागः, तस्य यागस्य यानि सत्राणि भवन्ति तानि सत्राणि यः अध्यासते तेषां तथा तत्र आयोजनं करोति, तेषाम् अनुसत्राणाम् अध्यासस्य ये तत्र अनुकरणं करोति अनुकुर्वन् तद्वत् सत्राणि अध्यासीत सोऽपि यः तद्वत् सत्राणां तत्र तेषां तथा स्वरूपं स्थापयति, आयोजनं करोति, सोऽपि अभ्युदयेन युज्यते। अभ्युदयेन नाम अभ्युदयः इत्युक्ते तत्र तत्तादृशसत्रविधानजन्यं यत् अपूर्वं तत् अपूर्वमेव तत्र स्वर्गसाधनं भवति। तत्र मीमांसायां सम्यक् अयं भूतः विचारः कृतः वर्तते। यतो हि यागादिकं यत् कर्म तत्र क्रियारूपं वर्तते। क्रियायाः स्थितिः तत्र उत्पद्यते, तिष्ठति, नश्यति, क्षणद्वयस्थायिनी भवति। तर्हि सोमेन यजे स्वर्गकामः इति वचनस्य वैयर्थ्यं स्यात्। यतो हि कारणं किं भवति? कार्यनियतपूर्ववृत्तिः कारणम्। यस्मिन् समये स्वर्गप्राप्तिः आवश्यकी भवति तस्मिन् समये सोमयागरूपक्रियायाः अभावात् तत्र कारणत्वं न सिद्ध्यति। तो स्वर्गे तत्र सोमेन यजेत स्वर्गकामः इत्यत्र सोमस्य स्वर्गप्राप्तिं प्रति
कारणतैव न तिष्ठति इति कृत्वा तत्र अपूर्वस्य कल्पनां कुर्वन्ति मीमांसकाः। सोमयाग विधानजन्यं यत् अपूर्वं तच्चापूर्वं स्वर्गप्राप्त्यव्यवहितपूर्वं तिष्ठति। कार्यनियत पूर्ववृत्तित्वस्य तत्र सत्त्वात् कारणत्वं तत्र तिष्ठति। एवमेव अत्रापि अभ्युदयः नाम अपूर्वं, तेन अभ्युदयतस्य अपूर्वं सम्प्राप्य सत्रायोजनजन्यं यत् फलं तत्फलं प्राप्नोति इत्यर्थः। एवं तत्र वेदे प्रतिपादितम्। यः विश्वसृक्यागसत्रं विश्वसृजः यानि सत्राणि तेषाम् अध्यासनं यः करोति तस्य तत्र अनुकुर्वन् यः अन्यः कश्चन विश्वसृजसत्राणि आयोजयति अध्यासयति सोऽपि तज्जन्यं यत् अपूर्वं तेन अभ्युदयं लभते इत्यर्थः। अशिष्टाप्रतिषिद्धं यत् अशिष्टमस्ति किन्तु अप्रतिषिद्धं वर्तते। य एवम् असौ हिक्कति, य एवम् असौ हसति, य एवम् असौ कण्डूयति, तस्य अनुकुर्वन् हिक्केच्च हसेच्च कण्डूयेच्च नैव तद्दोषाय स्याद् नाभ्युदयाय। तो शारीरक क्रियाणि यानि सन्ति यानि अकस्मात् भवन्ति शरीरे, यद्यपि ते तानि ताः क्रियाः शोभनाः नैव दृश्यन्ते। यः हिक्कति एवं यः अनायासेनैव हसति, किञ्चित् कारणं हासस्य नास्ति तथापि हसति। एवमसौ कण्डूयति, कण्डु कदाचिदपि कस्मिन्नपि अङ्गे भवितुमर्हेत्, तत्र परवशः जनः तत्र कण्डूयनं करोति। तस्यानुकुर्वन् यः कश्चन हिक्केच्च हसेच्च कण्डूयेच्च तादृशं क्रिया विधानं तस्य न च दोषाय भवति न च अभ्युदयाय अपूर्वजननाय भवति इति तस्य तात्पर्यं भवति। यस्तु खल्वेवम् असौ ब्राह्मणं हन्ति इति प्रतिषिद्धम्। न ब्राह्मणं हन्यात् न वा सुरां पिबेत् इति कश्चन नियमः शास्त्रेषु निर्धारितः वर्तते। कश्चन ब्राह्मणं हन्ति एवमसौ सुरां पिबति, तस्य अनुकुर्वन् ब्राह्मणं हन्यात् सुरं वा पिबेत् सोऽपि मन्ये पतितः स्यात्। अर्थात पापकर्मणः अनुकरणमपि पापजनकं भवति इत्यर्थः। अत्रापि अनेकानि पापकारणानि सन्ति। तेषु ब्राह्मणं हन्यात् सुरां पिबेत् इत्यस्य एव कथनं कथं वर्तते। क्षत्रियं हन्यात्, वैश्यं हन्यात्, शूद्रं वा हन्यात्, कमपि तत्र जनं हन्यात् इति तत्र उक्तिः भवेत्। भाष्यकारेण कथं ब्राह्मणं हन्यात् इत्युक्तिः वर्तते। एतस्य किं कारणं? सामान्येन उदाहरणानि नैव भवन्ति, तत्रापि कश्चन हेतुः भवति। यतो हि समाजस्य मार्गदर्शकत्वात् सर्वेषां शास्त्राणां वेदादीनां धारकत्वात् विद्यायाः सर्वमूलत्वात् ब्राह्मणस्य वैशिष्ट्यं वर्तते। ब्राह्मणहननेन सम्पूर्णस्य समाजस्य परम्परायाः, समाजपरम्परायाः, वैदिकपरम्परायाः अपि स्वतः एव हानिर्भवति इति कृत्वा सर्वथा दोषकरं ब्राह्मणहननम् इति धिया ब्राह्मणं हन्यात् इत्युक्तं वर्तते। एवमेव सुरापानमपि सर्वपापविधानहेतुः। सुरापानेन मत्ताः जनाः
विविधानि पापकर्माणि कुर्वन्ति। अतएव पापकर्मसाधनेषु सुरापानं प्रधानभूतं वर्तते। अतएव अन्यस्य कस्यचित् पदार्थपानस्य तत्र चर्चा भगवता भाष्यकारेण कृता। अयं विषयः उदाहरणद्वयमेतत् बहुषु अस्त्रेषु भगवता भाष्यकारेण प्रदत्तं वर्तते। महापातकेषु ब्राह्मणहननं सुरापानं वर्तते। तो महापातक विषये अनयोः प्राधान्यात् अत्र भगवता भाष्यकारेण निषिद्ध विषये ये यस्तु खल् एवम् असौ ब्राह्मणं हन्ति एवम् असौ सुरां पिबति इति तत्र उदाहरणं दत्तं। तस्यानुकुर्वं ब्राह्मणं मन्या सुरं वा पिबेत् सोऽपि मन्ये पतितः स्यात्। अर्थात् मुख्यकर्ता यथा पतितः भवति तथा तस्य अनुकर्तापि तत्र पतितः भवति इति कृत्वा एवमेव तस्य प्रकृति अनुकरणं यत् तत्र सर्वत्र तादृशमेव भवति। एवम् अत्रापि तत्र रि इत्यस्य अनुकरणं ऋतक् इत्यत्र लृतक् इति क्रियते चेत् तस्यापि तथैव कार्यादिकं भविष्यति इति तात्पर्यम्। तो अनुकार्यस्य दुष्टत्वात् अनुकरणेऽपि दुष्टत्वं मन्यते। अनुकार्यस्य साधुत्वात् अनुकरणेऽपि साधुता वर्तते। अनुकार्यस्य शिष्टाप्रतिषिद्धत्वात् अनुकरणेऽपि शिष्टाप्रतिषिद्धत्वं वर्तते। अनेन तत्र इत्थं सिद्ध्यते। अत्र भगवता भाष्यकारः भगवान् भाष्यकारः प्रतिपादयति विषमः तत्र उपन्यासः। अर्थात् भगवता यत् उदाहरणादिकं दत्तं वर्तते तत् प्रकृतिविषये उचितं नास्ति। उदाहरणं नाम किम्? लौकिक परीक्षकयोः यत्र दृष्टिसाम्यं तत् उदाहरणम्। यं विषयं कश्चन लौकिकोऽपि जानाति, लौकिकः नाम तत्र सामान्यः जनः, परीक्षकः नाम कश्चन विद्वान् जनः, उभयोः यत्र दृष्टिसाम्यं तदेव उदाहरणं भवितुमर्हति। उदाहरणशब्दस्य लक्षणं किञ्चित् वर्तते। ते विषमः उपन्यासः। यतो हि अत्र उदाहरणोदाह्ययोः तत्र औचित्यं न प्रतीयते। अतएव विषमः उपन्यासः। कथं? यश्चैवं हन्ति यश्चानुहन्ति उभौ तौ हतः। अर्थात् यः कश्चन ज्ञात्वा ब्राह्मणं हन्ति तस्य अनुकर्तापि ब्राह्मणं हन्ति। तो उभौ ब्राह्मणस्यैव हननं कृतवन्तौ। तो ब्रह्महत्याजन्यः यः दोषः सः दोषः तत्र पूर्वकर्तरि अपि भवति अनुकर्तरि अपि भवति। यश्चापिबति यश्चानुपिबति उभौ तौ पिबतः। यथा तत्र प्रथमः कर्ता यथा सुरां पिबति तस्य अनुकर्ता सुरां पिबति। उभौ तौ सुरापानौ कृतवन्तौ, सुरापानं कृतवन्तौ। यस्तु खल्वेवम् असौ ब्राह्मणं हन्ति एवम् असौ सुरां पिबेत् तस्यानुकुर्वन् स्नातानुलिप्तः माल्यगुणकण्ठः कदलीस्तम्भं छिन्द्यात् वयो वा पिबेत् न स मन्ये पतितस्य। किन्तु यः खलु ब्राह्मणं हन्ति सुरां पिबति तस्य अनुकर्ता स्नातानुलिप्तः। स्नातानुलिप्तः इत्यस्य तात्पर्यं किम्? स्वस्थचित्तः। यः स्नानं करोति, स्वकीय शरीरस्य सज्जां करोति, सः स्वस्थचित्तः भवति इति कृत्वा स्वस्थचित्तत्वम् अनेन ध्यत्यते।
यतो हि यः स्वस्थः स्यात् सः सम्यक् कार्यं कर्तुं नार्हति। अतएव स्नातानुलिप्तः इति तत्र विशेषणं भगवता भाष्यकारेण अत्र दत्तम्। माल्यगुणकण्ठः, माल्यगुणकण्ठः नाम माल्यार्पणं कस्य कंठे भवति? यः लोके अतीव सम्मान्यः भवति। कश्चनपि जनः स्वतः एव पुष्पमालां स्वकण्ठे नैव धारयति, कश्चन अन्यः पुष्पमालां तस्य मुख्यस्य जनस्य कंठे समर्पयति, एवं दृश्यते लोके। तो माल्यगुणकण्ठः, माल्यगुणः कंठे यस्य इति माल्यगुणकण्ठः। तो माल्यगुणकण्ठः, माल्यगुणकण्ठः इत्यनेन लोकमध्ये यस्य सम्मान्यं वर्तते तस्य यत् कार्यं तत् प्रकाशते, अकार्यं हि अप्रकाशं क्रियते तेन। एवमेव तस्य अनुकुर्वन् सः कदलीस्तम्भं छिन्द्यात् पयो वा पिबेत् स च पतितः न भवति। एवं ऋतक शब्दोऽपि यदा लृतकार्थे प्रयुज्यते तदा अपशब्दः। लृतक शब्दः यदा लृतकार्थे प्रयुज्यते तदा स अपशब्दः भवति। किंतु यदा अनुकार्यं प्रत्याययति, अर्थात लृतक इति शब्दः कश्चन मुख्यः शब्दः, तस्य अनुकरणम् अपरः लृतक शब्दः। तत्र लृतक शब्दः अनुकरणरूपः अनुकार्यं लृतक शब्दं बोधयति। अतः अनुकरण रूपः अयं लृतक शब्दः अपशब्दो न भवति इति कृत्वा तत्र दोषः नास्ति। तत्र शास्त्रस्य प्रवृत्ति भवितुमर्हति। दधि लृतकाय देहि, मधुलृतकाय देहि इत्यादौ तत्र यणविधानाय लृकारस्य उपदेशः आवश्यकः भवति इति अनेन भाष्य प्रतिपादनेन प्रतीयते। यतो हि तत्र अर्थभेदः भवति। एवमेव अग्रे भगवता भाष्यकारेण प्रतिपादितम्। एवं इहापि यः अपशब्दं प्रयुङ्क्ते इति तस्य अनुपूर्वन् अपशब्दं प्रयुञ्जीत सः अपि अपशब्दभाक् स्यात्। अर्थात यथा पूर्वं लौकिकेषु वैदिकेषु उदाहरणेषु प्रतिपादितम्, एवमपि यः एवं अपशब्दं प्रयुङ्क्ते, अर्थात केवलं ऋतक स्थाने लृतक इति सामान्येन प्रयुनक्ति, तस्य अनुकुर्वन् कश्चन अन्यः तथैव अपशब्दं प्रयुञ्जीत। तो यथा प्रथमः कर्ता अपशब्द भाग भवति तथा तस्य अनुकर्ता अपि अपशब्द भाग भवति इत्यर्थः। अत्र लृकारस्य उपदेशः तर्हि किमर्थः इत्युच्यते। तदा भगवान् भाष्यकारः कथयति, अयं तु अन्यः अपशब्द पदार्थकः शब्दः यदर्थे उपदेशः कर्तव्यः। अयं नाम अनुकरण रूपः अयं यः लृतक इति शब्दः सः अन्यः अपशब्द पदार्थकः। अपशब्द पदार्थकः इत्युक्ते तत्र अपशब्दः पदार्थः यस्य इति अपशब्द पदार्थकः। अपशब्द पदार्थकः इत्युक्ते अयं लृतक इति शब्दस्य अनुकरण रूपः अतएव अनुकार्यस्य वाचकः वर्तते।
अनुकार्यस्य वाचकत्वात् अयं तत्र शब्दः आवश्यकः भवति तस्य कार्यादि विधानाय यदर्थमेव अर्थात् तस्य कार्यस्य विधानाय एव ऋलृक् इति सूत्रे लृकारोपदेशः विहितः वर्तते इति तात्पर्यं वर्तते। न चापशब्दपदार्थकः शब्दः अपशब्दो भवति, अर्थात् यः कश्चन शब्दः अपशब्दं बोधयति सः अपशब्दो न भवति। न च अपशब्दपदार्थकः शब्दः अपशब्दो भवति। एतस्य किं तात्पर्यम्? अपशब्दपदार्थः अर्थात् अपशब्दबोधकः शब्दः अपशब्दः न भवति। यथा कश्चन तत्र सामान्यः जनः ग्राम्यः देवदीर्ण इति शब्दं वदति देवदत्तविषये। तस्य अनुकर्ता अयं गोपालः देवदीर्ण इत्याह। तो अत्र यः अन्यः कश्चन अयं गोपालः देवदीर्णो इत्याह इत्युक्तवान्, तस्य देवदीर्ण इति शब्दः अपशब्दो न भवति इत्यात्मतात्रयम्। अन्यथा किं स्यात्? अपशब्दोऽपि अपशब्दः स्यात्। तथैव भगवान् भाष्यकारः कथयति न च अपशब्दपदार्थकः शब्दः अपशब्दो भवति अवश्यं च एतदेव विज्ञेयम्। अर्थात इत्थम रूपेण एतस्य ज्ञानं सर्वैः करणीयं यत् अपशब्दबोधकः यः अपशब्दः सः अपशब्दः न भवति इति। यो हि मन्यते अपशब्दपदार्थकः शब्दः अपशब्दो भवति इति, अपशब्दो इत्येव तस्य अपशब्दः स्यात्, न चैषः अपशब्दः। तात्पर्यं किं? यो हि एवं मन्यते अपशब्दबोधक शब्दोऽपि अपशब्दो भवति। तर्हि अपशब्द यतो हि अपशब्द शब्दोऽपि अपशब्दबोधकः भवति। यथा गावी गोणी गोपो तलिका एते शब्दाः अपशब्दाः इत्युच्यते। तत्र अपशब्दः केषां वाचकः वर्तते? गावी गोणी गोपो तलिका एतेषां शब्दानां वाचकः भवति। तर्हि अपशब्दवाचकत्वात् अपशब्दोऽपि अपशब्दः स्यात्। किन्तु इत्थं नास्ति। अपशब्दशब्दस्तु शब्दत्वेनैव सर्वैः स्वीक्रियते। अतः अपशब्दबोधकः अपशब्दः यः वर्तते सः अपशब्दो न भवति इति भाष्यकारस्य तात्पर्यम्। अनेन किं ज्ञातम्? लृतक इत्यस्य यद अनुकरणं लृतक इति वर्तते, अयं गोपालः लृतक इत्याह। तत्र लृतक इति यः शब्दः सः अपशब्दः न भवति अनुकार्यबोधकत्वात्, अर्थात् शब्दमात्रबोधकत्वात्। चेत् अत्रापि लृतक शब्दः कमपि लृतकवाच्यः पदार्थं बोधयेत् चेत् तर्हि अयम् अपशब्दः स्यात्। किन्तु अयम् अनुकरणरूपः यः लृतक शब्दः सः अनुकार्यस्य लृतकस्य बोधकत्वात् अपशब्दो न भवति इति भाष्यस्य तात्पर्यं वर्तते। अतः भाष्यकारः कथयति न चैष अपशब्दः। तर्हि तत्र कार्यविधानाय दधृतकाय देहि मधुलृतकाय देहि इत्यादि यणादिकार्य विधानाय लिकारोपदेशः आवश्यकः। एवं रूपेण तत्र लिकारस्य उपदेशः करणीयः। अन्यत् अपि प्रयोजनं कथयति भगवान् भाष्यकारः लिकारोपदेशस्य।
अयं खल्वपि भूयोः अनुकरण शब्दः अपरिहार्यः यदर्थः उपदेशः कर्तव्यः साधु लृकारमधीते मध्रुलिकारमधीते एवं रूपेण तत्र कथयति। तत्र लृकारस्य उपदेशः आवश्यकः यत्र अनुकरणरूपः यः शब्दः यथा पूर्वम् अस्माभिः उक्तं लृतक् इत्यस्य लृतक् इत्यत् अनुकरणं वर्तते तर्हि साधु लृकारस्य यतो हि लृकार इति सद लृतक् इति विषये तथा कर्तुं शक्यते किन्तु लृ इति अनुकरणं तस्य लृकार इति कारप्रत्ययः वर्णात्कारः इति सूत्रेण तत्र कारप्रत्ययः भवति। अत्र लृकार इत्युक्ते लृ इति केवलं वर्णबोधकत्वं कारप्रत्ययेन भवति। तो अत्र साधु लृकारमधीते मधु लृकारमधीते इत्यत्र यण कार्यं भवति सा लृकारमधीते मध्लृकारमधीते इति तत्र यणादिकार्य विधानाय लृकारस्य उपदेशः करणीयः इति भाष्यकारः प्रतिपादयति। अयं खल्वपि भूयः अनुकरण शब्दः अपरिहार्यः अर्थात् लृतक् इति विषये कथञ्चित् कश्चन दोषः दातुं शक्यते यत् ऋतक् इत्युक्ते कश्चन लृतक् इति तत्र कथयति तत्र कश्चन मन्ये अपशब्दः स्यात् किन्तु लृकारस्य कथनं तु भवत्येव सर्वत्र अयं लृकारः अयं ऋकारः अयं ककारः अयं खकारः एवं रूपेण तत्र वर्णविषये व्यवहारः भवति। तो लृकारमधीते साधु लृकारमधीते मधु लृकारमधीते इत्यस्य किं तात्पर्यम्? साधु लृकारमधीते इति तत्र तु तात्पर्यम् आयाति तत्र यतो हि सम्यक्तया लृकारस्य उच्चारणं विदधाति अध्ययनं करोतु। मधु लृकारम् अधीते इत्यस्य किं तात्पर्यं भवति? मधु नाम माधुर्येण तस्य उच्चारणं करोति। माधुर्यमक्षरव्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लयसमृद्धं च षडेते पाठकागुण इति तत्र प्रतिपादितं वर्तते शिक्षाशास्त्रे। अत्र मधुशब्दः माधुर्ययुक्तं लृकारम् उच्चारयति अधीते वा एवं रूपेण तस्य तात्पर्यम् आगच्छति इति कृत्वा अत्र मध्लृकारमधीते इति भाष्यकारस्य उक्तिः वर्तते। अन्यथा मधुशब्दः केवलं मधुवाचकश्चेत् स्यात् तर्हि अत्र कथनस्य वैयर्थ्यं स्यात्। मधु नाम माधुर्ययुक्तं लृकारमधीते इत्यर्थः अर्थात् लृकारस्य उच्चारणं कया रीत्या करणीयं येन तस्य उच्चारणं सम्यक् अस्माभिः भवेत् इति तादृशम् अध्ययनं करोति इत्यर्थः। तत्र पुनः शंका भवति भवतु नाम लृकारमधीते इत्यर्थं तत्र लिकारोपदेशः आवश्यकः किन्तु तत्र अनुकार्यं किं यस्य एतदनुकरणं वर्तते लृ इति तदा उच्यते प्रश्नः भवति तथैव क्वस्थस्य पुनः एतत् अनुकरणम् अर्थात् एवं भूतः स लृकारः कुत्र उपदिष्टः वर्तते यस्य अनुकरणम् अयं लृकारः भवति यदर्थम् अत्र उपदेशः ऋलृक् इति सूत्रे लृकारस्य आवश्यकः भवति। भगवान् भाष्यकारः वदति क्लृपु सामर्थ्य इति धातौ तत्र लृ इत्यस्य उपदेशः वर्तते। अतएव तत्र उत्तरति क्लिपस्थस्य अर्थात् क्लिप धातौ यः लृ उपदिष्टः वर्तते तस्य अनुकरणम् अयं लृकारः इति उच्यते। यदि क्लिपस्थस्य क्लिपेश्च लत्वम् असिद्धं तस्य असिद्धत्वात् ऋकारे एव अच् कार्याणि भविष्यन्ति। अर्थात क्लिपि धातौ यः लृकारः उपदिष्टः वर्तते तद् घटकः यः लकारः यद्यपि साक्षात् तादृशः लकारः नास्ति लकारसदृशः लकारः एवं तत्र प्रतिपादितं वर्तते। तथैव अत्र लिलृक् तत्र ऋल्लिवर्णयोर्मिथा सावरणं वाच्यम् इति विषये अग्रेपि तथा प्रतिपादितं भवति। अत्र ऋकारः लृकारः द्विविधः एकः स्वररूपः एकश्च तत्र
व्यञ्जनसदृशा भवति। अचोर मध्ये अर्धमात्रिकः रेफा अर्धमात्रिकः लकारः भवति, तेन रि इति लृ इति तत्र निष्पद्यते। तस्य विषये सम्यक् विचारः सिद्धान्तकौमुद्यां महाभाष्ये च प्रति तत्र आगतः वर्तते सा विचारः एवं भूतः। तत्र रे लकारस्य असिद्धत्वात् लत्वम् असिद्धम् इति क्लिपेस्य लत्वम् असिद्धं, तेन ऋकारः एव तिष्ठति। तो सर्वाणि अचकार्याणि तत्र ऋकारे भवन्ति, ऋकारः तत्र तिष्ठत्येव नहि। तर्हि कथं तस्य अनुकरणं भवितुमर्हेत् इति तत्र भाष्यकारेण सः प्रश्नः समाहितः। किन्तु अत्रोच्यते भवेत् तदर्थेन नार्थः स्यात्, अर्थात इदं यत् अनुकरणं वर्तते तत् प्रयोगस्थस्य एतद् अनुकरणं। यतोहि तत्र लकारस्य यत् या असिद्धि भवति तत्र यतोहि सामान्येन कुत्रापि कृपु सामर्थ्ये ऋकारस्य तत्र लकारः भवति कृपोरोलः इति सूत्रेण, पूर्वत्र सिद्धम् इति सूत्रेण तस्य असिद्धत्वं भवति। तेन तत्र ऋकारः तिष्ठति, ऋकारः न भवति इति तात्पर्यं वर्तते। किन्तु पूर्वत्र सिद्धम् इति सूत्रस्य प्रवृत्तिः कुत्र भवति? यदा साधुत्वविधानं भवति, साधुत्वविधानं साधुविधानसमये भवति, किन्तु कश्चन प्रयोगः सूत्रैः साधितः वर्तते। तो सिद्धा यः प्रयोगः तन्निष्ठा यः लृकारः तस्य लृकारस्य अनुकरणं कर्तुं शक्यते। तत्र पूर्वत्र सिद्धमिति सूत्रस्य प्रवृत्तिः न भवितुमर्हति। अतः तत्र लकारस्य असिद्धत्वम् अनपि स्यात्। फलतः तत्र लृकार विषये कार्य संपादनाय लृकारोपदेशः आवश्यकः भवति इति भाष्यकारस्य तात्पर्यम्। अतः भगवान् भाष्यकारः प्रतिपादयति भवेत् तदर्थेन, अर्थात साधुत्व विधान समये पूर्वत्र सिद्धम् इति सूत्रस्य प्रवृत्तेः सत्वात् लकारस्य असिद्धत्वं भवितुमर्हति। तेन तत्र प्रयोजनं लृकारोपदेशस्य नास्ति। अयं तु अन्यः क्लिपिस्थपदार्थकः शब्दः। अन्यः नाम साधुत्वावस्थायां यत्र तस्य प्रयोगः भवति, प्रयोगावस्थायां पूर्वत्र सिद्धमिति सूत्रस्य प्रवृत्त्यभावात् तत्र लृकारस्य असिद्धत्वं न स्यात्। तत्रस्थः यः लृकारः तस्य यदानुकरणम् अस्माभिः विधीयते तत्र यणादिकार्यविधानाय लृकारस्य उपदेशः आवश्यकः इति भाष्यकारः कथयति। यदर्थः उपदेशः कर्तव्यः एवं रूपेण प्रतिपादयति। भाष्यकारः पुनः कथयति न कर्तव्यः, तदर्थमपि न कर्तव्यं। किम् इदम् अवश्यं कर्तव्यं प्रकृतिवद् अनुकरणं भवति। अर्थात तदर्थं तत्र न कर्तव्यम्। ऋतक इत्येव वर्तते या ऋकारः इत्येव वर्तते, तत्र अनुकरणं यः भवति लृतक इत्यत्र ऋकार इत्यत्र एका परिभाषा अत्र स्वीक्रियते, प्रकृतिवत् अनुकरणं भवति। यादृशी प्रकृतिः तस्य यत् अनुकरणं तत्र प्रकृतौ यत् कार्यं भवति तद् अनुकरणेऽपि भवति इति प्रकृतिवत् अनुकरणम् इत्यस्य तात्पर्यम्। अत्र किं प्रमाणं यत् प्रकृतिवत् अनुकरणं भवति? यथा पचन्तु पचन्तु इति कश्चन वदति, तेन द्विः पचन्तु इति, तत्र अयं द्विः पचन्तु इत्याह। पचन्तु पचन्तु इति वारद्वयं कश्चन वक्ति, तस्य अनुकर्ता कथयति अयं द्विः पचन्तु इत्याह।
अत्र द्विः पचन्तु इति अनुकरणम्। प्रथमं पचन्तु पचन्तु द्विः पचन्तु इति यत् करणं तत् अनुकार्यं वर्तते। तो अत्र प्रकृतिवद अनुकरणम् इति परिभाषा स्वीक्रियते तर्हि द्विः इति अतिगन्तं पदं तस्मात् परं पचन्तु इति तिगन्तं पदं तिङ्ग तिङ्गः इति सूत्रेण द्विः इति अतिगन्तात् परः यः परं यत् तिगन्तं पचन्तु इति पदं तत् सर्वात् उदात्तं भवति। प्रकृतिवद अनुकरणं न चेत् स्यात् तर्हि द्विः इत्यपि असुबन्तं पचन्तु इत्यपि अतिगन्तं वर्तते अनुकरणत्वात्। यतो हि क्रियाबोधकत्वं तत्र पचन्तु इत्यत्र नास्ति, द्विः इत्यत्र द्वित्वबोधकत्वं नास्ति। अस्माद्धेतोः तत्र सुबन्तत्वाभावात् तिङन्तत्वाभावात् तिङ तिङ इति सूत्रस्य प्रवृत्तिरेव न स्यात्। तो तस्य सूत्रस्य प्रवृत्तेः प्रकृतिवदनुकरणम् अत्र भवति। प्रकृतिः यत्र द्विः पचन्तु इति यत्र से मुख्यस्य जनस्य कथनं यद् वर्तते तस्य अनुकरणं भवति द्विः पचन्तु इति द्विः पचन्तु इत्याह इति तत्र वाचकस्य जनस्य तत्र प्रकृतिवद अनुकरणम् इत्यनेन तत्रापि द्विः इति पदे सुबन्तत्वस्य पचन्तु इत्यत्र तिङन्तत्वस्य आरोपात् अत्र तिङ तिङ इति सूत्रेण निघातः भवति। एवं अग्नि इत्याह अग्निः अग्नि अग्नयः। तो अग्निः अग्नि इति द्विवचनान्तं यत् ईकारान्तं पदं भवति ईदुद्विवचनं प्रगृह्यम् इति सूत्रेण तस्य प्रकृति तत्र प्रगृह्य संज्ञा भवति। अत्र अग्नि इत्याह इति अग्नि शब्दः यः वर्तते सद्विवचनान्तः नास्ति, यतो हि अनुकरणं वर्तते तत्, तर्हि तस्य प्रगृह्य संज्ञा अपि न स्यात्। तो प्रगृह्य संज्ञा विधानाय प्रकृतिवदनुकरणम् इत्यस्य आश्रयणं विधाय अत्र द्विवचनत्वम् आरोप्यते। तेन अग्नि इत्यस्य ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्य संज्ञा भवति। एवम् अत्रापि यः यत् अनुकरणं लृकार इति भवति तस्यापि तत्र अस्त्वारोपः भवति। अस्त्वारोपात् तत्र तत्कार्यं भवति। तदर्थं तत्र लृकारस्य उपदेशस्य आवश्यकता नास्ति। अत्रापि उच्यते यदि प्रकृतिवद अनुकरणं भवति इत्युच्यते अपशब्द एव असौ भवति। कुमार लृतक इत्याह ब्राह्मण लृतक इत्याह अपशब्दः हि अस्य प्रकृतिः। भवतु नाम अनुकरणेन तत्र तस्य ग्रहणं कर्तुं शक्यते, किन्तु यः लृतक इति शब्दः सः कीदृशः? यतो हि न शब्दः अपितु अपशब्दः। तस्य अनुकरणमपि अपशब्दपदार्थकत्वात् अपशब्दबोधकत्वात् अपशब्दत्वेनैव तस्य ग्रहणं स्यात्। साधुषु एव शास्त्राणि प्रवर्तन्ते न असाधुषु इति अस्माकं कश्चन राद्धान्तः वर्तते। तर्हि कुमारी लृतक ब्राह्मणी लृतक अत्र सूत्र प्रवृत्ति कथं स्यात् अर्थात् यणादिकार्यं कथं स्यात्? तदा उच्यते न च अपशब्दः प्रकृतिः न हि अपशब्दा उद्यंसे उपदिश्यन्ते न च अनुपदिष्टा प्रकृतिरस्ति। तात्पर्यं किम् एतस्य भाष्यस्य? भाष्यकारः कथयति यत् प्रकृतिः या भवति सा साधु शब्दस्य भवति। असाधु शब्दानां प्रकृति न भवति। प्रकृतिर्नाम तो प्रत्यय विद्युद्देशतावच्छेदकाक्रांतत्वं प्रकृतित्वम्, अर्थात प्रत्ययानां यत् उद्देश्यं भवति तत् प्रकृति। प्रत्यय विद्युद्देशतावच्छेदकाक्रांतत्वं प्रकृतित्वम्। तो प्रत्यय विद्युद्देशतावच्छेदकाक्रांतत्वं कुत्र भवति? साधु शब्देषु भवति, असाधु शब्देषु न भवितुमर्हति। यतो हि साधुष्वेव शास्त्राणि प्रवर्तन्ते न साधुषु।
अत्र लृतकः इति प्रकृतिरस्ति चेत् तर्हि तत्र अपशब्दत्वं नास्ति। अतएव न च अपशब्दः प्रकृतिः, न हि अपशब्दः उपदिश्यन्ते। यत्र कुत्रापि उपदेशः भवति तत्र शब्दानाम् अर्थात् साधुशब्दानाम् उपदेशः। साधुशब्दानाम् उपदेशे तेषां शब्दानां या प्रकृतिर्भवति सः शब्दत्वेनैव तस्याः प्रकृतेरपि ग्रहणं भवति, न अपशब्दः भवति। तर्हि यस्य शब्दस्य उपदेशः नास्ति, यतो हि सर्वे शब्दाः उपदेष्टाः न सन्ति किल, तर्हि तेषां प्रकृतेः स्वरूपस्य ज्ञानं कथं स्यात् इत्यपि काचन जिज्ञासा भवितुमर्हति। तस्मिन् विषये उच्यते प्रकरणाद्धिशास्त्रीया प्रकृतिः आश्रिता। प्रकरणादपि तादृशस्याः प्रकृतेः ग्रहणं भवति। यादृशं प्रकरणं तया रीत्या तेषां शब्दानां साधुत्वस्य अनुमानं नाम तत्र तेषां तेन रूपेण परिज्ञानं क्रियते तात्पर्यतः। यतो हि कार्यं शास्त्रान्वितमेव शास्त्रनिबन्धितमेव गृह्यते, तस्यैव अतिदेशः अपि भवति यत्र कुत्रापि। अर्थात् प्रकृतिवद अनुकरणं यत्र भवति तत्र शब्दं मत्वैव तत्र तादृशानि कार्याणि विधीयन्ते। यथा द्विपचन्तु इत्यत्र अग्नि इत्यत्र द्विपचन्तु तिङ्गतिगा इति सूत्रेण अत्र सर्वानुदात्त विधानं भवति, अग्नि इत्यत्र प्रगृहिसंज्ञा विधानं भवति। एवं लृतक इत्यस्य अनुकरणं यद् लृतक शब्दः तत्रापि तत्र प्रकृतिम् अतिदिश्य तन्निमित्तकं तदुद्देशकं यत् कार्यं तत् कार्यं तत्र अतिदिश्यते। शब्दं मत्वैव अपशब्दं मत्वा तत् कार्यं न भवति इत्यर्थः। यतो हि अपशब्दः यः भवति सः शास्त्रीया प्रकृतिः न भवति अनुपदिष्टत्वात्, अतः अपशब्दत्वं शास्त्रीयं कार्यं तत्र नास्ति। अतः तत्र अतिदेशोऽपि न कर्तुं न शक्यते। साधुष्वेव शास्त्राणि प्रवर्तन्ते न साधुषु इति सर्वं मनसि निधाय एव भाष्यकारः तत्र पूर्वं लृकारोपदेश प्रयोजन निरूपण समये तत्र कथितं वर्तते। लृकारोपदेशो यदृच्छाशक्तिजानुकरण प्लुताद्यर्थ अशक्तिजानुकरण प्लुताद्यर्थ इत्युक्तवान्। तेन किम् आयातम्? अर्थात् अशक्त्या केनचित् ऋतक इति वक्तव्ये लृतक इति कथयति, तत्रापि तस्य कार्यविधानाय अत्र लृकारोपदेशः क्रियते इति तत्र शंका भवति। यतो हि अत्र ऋतक इति शब्दः नास्ति, लृतक इति वर्तते। कथं शास्त्रस्य प्रवृत्तिः स्यात् तत्र? तदा उच्यते एकदेश विकृतस्य अनन्यत्वात् प्लुत्यादयः इत्युच्यते। एकदेश विकृतमनन्यवत् भवति, तेन प्लुत्यादयोऽपि भविष्यन्ति। एकदेश विकृत मनन्यवत् इत्यस्य किं तात्पर्यम्? अर्थात् कस्यचित् व्यक्तिविशेषस्य एकस्य अवयवस्य हानिर्भवति चेत् तत्र तद् व्यक्ति भिन्नत्वं न आगच्छति। तत्रैव अन्यत्र उदाहरण यद्यपि यत्र उदाहरणं नास्ति अन्यत्र उदाहरणं वर्तते। यतो हि इयं परिभाषा बहुत्र भगवता भाष्यकरेण स्मृता वर्तते। छिन्ने पुच्छे शून्यश्व एव नाशो न च गर्धवः इति कश्चन उदाहरण विशेषः अन्यत्र दत्तः वर्तते। अर्थात् यस्य कस्यापि शूनः पुच्छस्य तत्र हानिर्भवति तर्हि सः श्व एव स्वीक्रियते, अश्वः गर्धवः वा न स्वीक्रियते। एवं रूपेण सम्पूर्णः ऋतक शब्दः कश्चन अशक्त्या ऋतक इत्युच्चरितव्ये लृतक इति उच्चारयति,
तत्रापि ऋतक शब्दत्वमस्त्येव, किंतु तत्र लृ इति वर्तते। अतः ऋतक शब्द ग्रहणेन लृतक शब्दस्यापि ग्रहणं स्यात् एकदेश विकृतमनन्यवतिति न्यायेन, किन्तु तत्र लृकारः पठितः वर्तते, तस्य कार्यविधानाय लृकारोपदेशः आवश्यकः इति अशक्तिजानुकरणस्य तात्पर्यः। तेन प्लुतादिकार्याणि भविष्यन्ति। अर्थात् क्लिप्तशिखा इत्यत्र प्लुतः स्यात्। एवमेव क्लिप्तः इत्यत्र उदात्तत्वं स्यात्, अनुदात्तत्वं स्यात्। यतो हि क्लिप्तशिखा इति उदाहरणत्रय तत्र कार्यत्रयस्य उदाहरणं भवति। प्लुतस्यापि उदाहरणं भवति, उदात्तस्यापि उदाहरणं भवति। पृथिवीनां तत्र भवति, एवं उदात्तस्यापि उदाहरणं भवति। तर्हि उदाहरणद्वयम् इति वक्तुं शक्यते। यतो हि तत्र गुरोरण्तोऽनन्तापेकैकस्य प्राचाम् इति सूत्रेण क्लिप्तशिखा इत्यत्र कार्यद्वयस्य विधानं भवति। प्लुतस्य अपि विधानं भवति, अथ च उदात्तस्यापि विधानं भवति। क्लिप्तः इत्यत्र सतिशिष्टस्वरत्वात् तकारघटकः आकारः प्रत्ययः स्वरः तत्र उदात्तः भवति। तेन अनुदात्तं पदमेकवर्जमिति सूत्रेण क्लिप्त इत्यत्र यः लृ भवति सः अनुदात्तः भवति। प्रक्लिप्तो इत्यत्र गतिरनन्तरः इति सूत्रेण पूर्ववति प्रकृतिस्वरस्य विधानात् प्रघटकः यः आकारः सः उदात्तः भवति। क्लिप्त इत्यत्र लृकारः तकारघटकः अकारश्च अनुदात्ताः भवन्ति। अनन्तरम् उदात्तादनुदात्तस्य स्वरित इति प्रघटकात् अकारात् उदात्तात् परः यः लृकारः सः स्वरितः भवति। एवं रूपेण एतानि उदाहरणानि तत्तदन्तति। प्लुतादयः इति कारणेन प्लुतिः तत्र उदात्तानुदात्तादयः स्वरितादि स्वरः एवं रूपेण तेषां तथा विधानं तत्र विहितं वर्तते। अत्रापि काचन शंका भवति, एकदेश विकृतमनन्यवत् इति न्यायस्वीकार्य। का च शंका तत्रोच्यते। यदि एकदेश विकृतमनन्यवत् भवति इत्युच्यते राज्ञः क च राजकीयम् अल्लोपो नः इति प्राप्नोति। तो राज्ञः कः च इति सूत्रेण राज्ञः इदं राजकीयम्। अत्र राजन् शब्दात् क प्रत्यये कृते सति अनन्तरं छ प्रत्यये कृते सति राजकीयम् इति रूपं निष्पद्यते। अत्रापि राजन् शब्दः अस्ति राजकीयम् इत्यत्रापि। तेन राजन ईय राजक ईय क प्रत्ययः संजातः। राजक ईय इत्यवस्थायाम् अल्लोपो नः इति सूत्रेण अत्र अनः अकारस्य लोपः स्यात्। एकदेश विकृतमनन्यवत् इति सूत्रेण तस्य राजन् इति मत्वा तेन राजकीयम् इति रूपं न भवितुमर्हति। कथं राजकीयम् इति रूपम्? अत एव सर्वत्र एकदेश विकृतमनन्यवत् इति परिभाषां प्रति कश्चन किञ्चित् वक्तुं शक्यते। तदा उच्यते एवं न, एकदेश विकृतमनन्यवत् षष्ठी निर्दिष्टस्य यत्र षष्ठ्याः निर्देशः भवति तत्र एकदेश विकृतमनन्यवत् इति परिभाषा प्रवर्तते। तदा उच्यते यदि षष्ठी निर्दिष्टस्य इत्युच्यते क्लिप्तशिखा इति प्लुतो न प्राप्नोति, न हि यत्र ऋकारः षष्ठी निर्दिष्टः, कस्तर्हि रेफः। तदा उच्यते क्लिप्तशिखा इत्यत्र षष्ठी निर्देशः नास्ति, तर्हि कथम् अत्र प्लुत कार्यं स्यात्? न हि यत्र ऋकारः षष्ठी निर्दिष्टः, कस्तर्हि रेफः षष्ठी निर्दिष्टः वर्तते। तत्र उच्यते ऋकारोऽपि अत्र षष्ठी निर्दिष्टः। कथम्? अविभक्तिकः निर्देशः। कृपः उः रः लः इति कृपोरोलः इति छेदः। अत्र रः इति
यः ऋकारः वर्तते उः इति ऋकारः सोऽपि षष्ठीनिर्दिष्टः वर्तते। तेन तस्य ऋकारस्य षष्ठीनिर्दिष्टत्वात् अत्र किं नाम तत्र एकदेशे विकृतवनिति परिभाषायाः अत्र प्रवृत्तिर्भवति भविष्यति। अत्र क्लृप्त इत्यत्र लृकारस्य सत्वादपि तत्र ग्रहणं भविष्यति, फलतः वृद्ध्यादिकार्य प्लुतादिकार्यं भविष्यति इति भगवता भाष्यकारस्य प्रतिपादनं वर्तते। पुनः भाष्यकारः भिन्नरीत्या प्रतिपादयति अथवा पुनरस्तु अविशेषेण। तो अयं विषयः यतोहि अग्रे तत्र विचारः बहवः तत्र भूयान् वर्तते कृत्वा एतस्मिन् विषये वयं श्वः विचारयिता स्मः। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।